श्री नवग्रह मंगल स्तोत्र। भास्वान् काश्यप गोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरु शशि शोणिजमित्रं सदा शुक्रार्केतुरिपो कलिंग विषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुल पूर्व दिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः ग्योरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समीदूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिचा सोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरु शशि शोणिजमित्रं सदा शुक्रार्केतुरिपो कलिंग विषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुल पूर्व दिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। गौरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्विषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक प्रजापतियमौ देवौ धनुस्यासनः षड्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समीदूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षड्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशिशोणिजमित्रं सदा शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः त्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः गौरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्विषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको। नस्तोस्तोतुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इंद्राणी मघवासुर बुधशनि मित्रे रवीन्दु अरि। षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमीशमदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः। षट्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः। षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः। चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपति सच्चित्रगुप्तः खगः। षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत सुखकरं सौभाग्यसंवर्धनं। यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं। श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित। षट्त्रिस्थो दशमः शुभो गुरुशशि शोणिजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते। मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः। शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः। द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। गौरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते। भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः। पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः। सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तोतुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इंद्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि। षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमीशमदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः। षट्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः। षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः। चित्रांक ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपति सच्चित्रगुप्तः खगः। षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं। यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित। षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते। मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपहसितरुचिः स्वच्छोत्रिगोत्रोद्भवो। वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः। शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः। द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। ग्योरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते। भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो। बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो। देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः। पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः। सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको। नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि। षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो। नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः। षट्त्रिस्थः शुभक्रं समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो। यः पैठेन सिगोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः। षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः। चित्रांक ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपति सच्चित्रगुप्तः खगः। षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं। यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित। षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते। मध्ये वर्तुलपूर्वदिङ्मुख इनः। कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपहसितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निजदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। गौरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुस्यासनः षड्त्रिस्थः शुभक्रं समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेनसि गोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षड्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशि शोणिजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपहसितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निजदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। गौरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः। षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्य शूर्पासनो यः पैठेन गोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपति सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशि शोणिजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः त्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। ग्योरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रुधनुर्मीनपः सप्ताङ्कद्युषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुष्यासनः षड्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्य शूर्पासनो यः पैठेन सिगोत्रजः खलु समीदूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सोरिचन्द्रस्थितः षड्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः शितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निषडाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः त्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः ग्योरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्विषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमीशमदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुष्यासनः षड्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्य शूर्पासनो यः पैठेन सिगोत्रजः खलु समीदूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सोरिचन्द्रस्थितः षड्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतु जैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्क ध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशि शोणिजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपहसितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। ग्योरिः षड्त्रिगणः शुभोत वसुधास्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्विषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवः पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक प्रजापतियमौ देवौ धनुस्यासनः षट्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठेन सिगोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं। यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचासोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजोरुणरुचिः सिंहाधिपोर्कः समित षट्त्रिस्थो दशमः शुभो गुरुशशि शोणिजमित्रं सदा। शुक्रार्केतुरिपोकलिङ्गविषयेषोऽग्नीश्वरौ देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपहसितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निसदाद्यगः शुभफलो नारिरबुधार्कप्रियः शातां यामुनदेशपर्णसमिद कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खारिदः। द्विधमो वृश्चिकमेषपोश्च सुहृदः सूर्येन्दुजीवः स्मृताः। ज्योरिः षड्त्रिगणः शुभोत वसुधा स्कन्दौ क्रमाद्देवते। भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपामार्गो त्रिगोत्रोद्भवो बाणेशान दिशौ हितो रविसितौ शत्रु स्मृतः शीतगुः। कन्यायुग्मपतिर्दशाष्टमच्युतः षण्नेत्रगः शोभनो देवौ केशव पुरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽश्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितौ शत्रोधनुर्मीनपः सप्ताङ्कद्विषुते हितौ कुशुर्गुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः सितनिवा पूर्वामुख पञ्चको नस्तोस्तो तुलगोपति खलु महाराष्ट्रेश औदुम्बरी। इंद्राणी मघवासुरौ बुधशनि मित्रे रवीन्दु अरि षट्सप्ताब्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समदितो सौराष्ट्रपः काश्यपो नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक प्रजापति यमौ देवौ धनुस्यासनः षड्त्रिस्थः शुभक्रम समीरविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बरबरदेशपः तिमिरभो नैऋत्य शूर्पासनो यः पैठेन सिगोत्रजः खलु समीदूर्वामुखं दक्षिणे। कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षड्त्रिस्थः शुभकोर्काय उदितः कुर्यात् सदा मङ्गलम्। केतुजैमिनि गोत्रजः कुशसमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपते सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः फलास सदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापोघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिदं श्रीकालिचा सोचितं श्रोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्।